गायत्री त्रिशुभ्रगदनिशुभङ्गद्या सहव्रातश्री आककंसो देवी शम्यन्वादगदाजाशतपदास्त्रिपदाचाचक्रपदा विछन्दाचार्चसछन्दा सुजीवी सम्यन्दुद्भाषास्तोमासा छन्दस आप्रदः शप्रमारिकया सतदैव्या पूर्वे कामन्दामनदशधीरा अन्यालेविरे रत्यो नरस्मीन्नां जागतो दूरमुदैति दैवं तदसुतस्य तथैवैति दूरङ्गमं ज्योतिकां ज्योति रेकं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ जयनगरवाण विशोमणि विनोदिने गणवन्दो विदधे कुदीराजपूर्वं लक्ष्मन्दाभजानां तन्मे मनः शिवसङ्कल्पमस्तु। ज्ञानमुदचेतो दृश्योतिरन्तरमतं प्रजासु जन्मस्मान् क्रियते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। तेनेदं भूतं भवनं भवति परिगृहीतं तेन सर्वं वा तेन स्थायते सतहोदा तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन्निजः सामतजोगं स्मृतिधारधनाभाविवाराः संचितगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुकारते स्वानिवदनं अनुज्ञाने नीयते